श्री गुरुचरणं श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वृत्तं मन्दाक्रान्ता। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षाणुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरण त्वां शरण्यां प्रपद्ये। आविर्भावकलशजलदावध्वरे वापि यस्याः स्थानं यस्या सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरणवधिगुणा स्तूयसे सा कथं त्वं स्तोतव्यत्वं दिशति भवती देहिभिर्स्तूयमाना तामेव त्वाम् अनितरगतिः स्तोतुमाशं समानः। सिद्धारम्भ सकलभुवन श्लाघनीयो भवेयं सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। यत्सङ्कल्पात् भवति कमले यत्र देहिन्यमीषां जन्मस्थेम प्रलयरचना जङ्गमानां तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। निष्प्रत्यूह प्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं शेषश्चित्तं विमलमनसां मौलयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्या विशेषाः। उद्देश्य त्वं जननि भजतो रुञ्जितोपाधिगन्धं प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन् मानसं नः। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीश प्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या ददति युवयो रक्षसार प्रचारम्। अस्येषाना त्वमसि जगत संश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। त्वामेवाहु कतिचिदपरे त्वत्प्रियं लोकनाथं किं तैरन्तकलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः। आपन्नार्ति प्रशमनविधौ बद्धदीक्षस्य विष्णोः आचक्युस्त्वां प्रियसहचरी मैकमत्योपपन्ना प्रादुर्भावैरपि समतनुः
प्राद्वमन्वीयसे त्वं दूरोक्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः धत्ते शोभां हरिमरकते तावकी मूर्तिराध्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्यां गच्छन् युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुष किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्षयो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे भर्तु सरसिजमये भद्रपीठे निषण्णा अम्बोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्तगितभुवनैर्पुष्कलावर्तकाद्यैः क्लिप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाम् अमृतसहजे विष्णुवक्षस्थलस्थां शापाक्रान्ता शरणमगमन् सावरोधा सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आर्तत्राणव्रतिभिरमृता सारनीलाम्बुवाहैः अम्भोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यामहमहमिकां तन्वते सम्पदोगाः योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहात् अम्बरादम्बुदेवा धारानिर्त्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिता स्रग्विण सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयां ते जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं सेवे देवीत् दशमहिला मौलिमालर्चितं ते सिद्धिक्षेत्रं शमितविभदां सम्पदां पादपद्मं यस्मिन्नीशन्निमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे
वासुदेवस्य धन्या सानुप्रासप्रकटितदयै सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः धर्मे तापत्रयविरचिते गाढतप्तं क्षणं मा आकिञ्चन्यग्लपितमनघैरार्द्रयेथाः कटाक्षैः सम्पद्यन्ते भवभयतमी बाणवस्त्वत्प्रसादात् भावा सर्वे भगवति हरौ मुक्तिमुद्वेलयन्तः याचे किं त्वाम् अहमिह यत शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूय प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणाम् अविकलनिधि कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत्पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत्पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।